अथ त्रिसप्ततितमः सर्गः। यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम्, तस्मिंस्तु दिवसे वीरो युधाजित्समुपेयिवान्। पुत्रः केकयराजस्य साक्षात् भरतमातुलः, दृष्ट्वा पृष्ट्वा च कुशलम् राजानमिदमब्रवीत्। केकयाधिपती राजा स्नेहात् कुशलमब्रवीत्, येषाम् कुशलकामोऽसि तेषाम् सम्प्रत्यनामयम्। स्वश्रीयम् मम राजेन्द्र द्रष्टुकामो महीपतिः, तदर्थमुपयातोह मयोध्याम् रघुनन्दन। श्रुत्वा त्वहमयोध्यायाम् विवाहार्थम् तवात्मजान्, मिथिलामुपयातांस्तु त्वया सह महीपते। त्वरयाभ्युपयातोऽहम् द्रष्टुकामः स्वसुः सुतम्। अथ राजा दशरथः प्रियातिथिमुपस्थितम्, दृष्ट्वा परमसत्कारैः पूजनार्हमपूजयत्। ततस्तामुषितो रात्रिम् सह पुत्रैर्महात्मभिः। प्रभाते पुनरुत्थाय कृत्वा कर्माणि तत्त्ववित्, ऋषींस्तदा पुरस्कृत्य यज्ञवाटमुपागमत्। युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः, भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः। वसिष्ठं तु पुरस्कृत्वा महर्षीन परानपि, वसिष्ठो भगवानेत्य वैदेहमिदमब्रवीत्। राजा दशरथो राजन् कृतकौतुकमङ्गलैः, पुत्रैर्नरवरश्रेष्ठो दातारमभिकाङ्क्षते। दातृप्रतिगृहीतृभ्याम् सर्वार्थाः सम्भवन्ति हि, स्वधर्मम् प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम्। इत्युक्तः परमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यम् परमधर्मवित्। कः स्थितः प्रतिहारो मे, कस्याज्ञाम् सम्प्रतीक्षते? स्वगृहे को विचारोऽस्ति यथा राज्यमिदम् तव? कृतकौतुक सर्वस्व वेदिमूलमुपागताः, मम कन्या मुनिश्रेष्ठ दीप्ता बह्नेरिवार्चिषः। सद्योऽहम् त्वत्प्रतीक्षोऽस्मि वेद्यामस्याम् प्रतिष्ठितः, अविघ्नम् क्रियताम् सर्वम्, किमर्थम् हि विलम्ब्यते? तद्वाक्यम् जनकेनोक्तम् श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि। ततो राजाभिदेहानाम् वसिष्ठमिदमब्रवीत्, कारयस्व ऋषे सर्वामृषिभिः सह धार्मिक। रामस्य लोकरामस्य क्रियाम् वैवाहिकीम् प्रभो, तथेत्युक्त्वा तु जनकम् वसिष्ठो भगवान् ऋषिः। विश्वामित्रम् पुरस्कृत्य शतानन्दम् च धार्मिकम्, प्रपामध्ये तु विधिवद् वेदिम् कृत्वा महातपः। अलञ्चकारताम् वेदिम् गन्धपुष्पैः समन्ततः, सुवर्णपालिकाभिश्च
चित्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैः शरावैश्च धूपपात्रैः सधूपकैः शङ्खपात्रैः श्रुवैः श्रुघ्भिः पात्रैरर्घ्यादिपूजितैः लाजपूर्णैश्च पात्रीभिः रक्षतैरपि संस्कृतैः दर्भैः समैः समास्तीर्य विधिवन् मन्त्रपूर्वकम् अग्निमाधाय तम् वेद्याम् विधिमन्त्रपुरस्कृतम् जुहावाग्नौ महातेजा वसिष्ठो मुनिपुङ्गवः ततः सीताम् समानीय सर्वाभरणभूषिताम् समक्षमग्नेः संस्थाप्य राघवाभिमुखे तदा अब्रवीज्जनको राजा कौशल्यानन्दवर्धनम् इयम् सीता मम सुता सह धर्मचरी तव प्रतीच्य चैनाम् भद्रम् ते पाणिम् गृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद् राजा मन्त्रपूतम् जलम् तदा साधु साध्विति देवाना ऋषीणाम् वदताम् तदा देवदुन्दुविनिर्घोषः पुष्पवर्षो महानभूत् एवम् दत्त्वा सुताम् सीताम् मन्त्रोदकपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणागच्छ भद्रन्ते उर्मिलामुद्यताम् मया प्रतीच्य पाणिम् गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्त्वा जनको भरतम् चाभ्यभाषत गृहाण पाणिम् माण्डव्याः पाणिना रघुनन्दन शत्रुघ्नम् चापि धर्मात्मा अब्रवीन्मिथिलेश्वरः श्रुतकीर्तेर्महाबाहो पाणिम् गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणीन् पाणिभिरस्पृशन् चत्वारस्ते चतुश्रीणाम् वसिष्ठस्य मते स्थिताः अग्निम् प्रदक्षिणम् कृत्वा वेदिम् राजानमेव च ऋषींश्चापि महात्मानः सह भार्या रघूद्वहाः यथोक्तेन ततश्चक्रुर्विवाहम् विधिपूर्वकम् पुष्पवृष्टिर्महत्यासी दन्तरिक्षात् सुभास्वरा दिव्यदुन्दुविनिर्घोषैर्गीतवादित्रनिस्वनैः नृतुश्चाप्सरः सङ्घा गन्धर्वाश्च जगुः कलम् विवाहे रघुमुख्यानाम् तदद्भुतमदृश्यत ईदृशे वर्तमाने तु तुर्योद्घुष्टनिनादिते त्रिरग्निम् ते परिक्रम्य ऊहुर्वार्या महौजसः अथोपकार्यम् जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घः सबान्धवः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 73वां सर्गः।